हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 38तमं दिनम्। अस्तु, so we are going to look up we are going to start that Laghu Parisha answer review. Those who already attempted and waiting for review, you can watch this, but if you plan to write the exam later, you can drop off or you can watch this video later after you complete the exam. If you are watching from YouTube, you will have that question paper link in the course page. You can find the course page link and question paper link in the description. So now we will start with the answer review. उत्तराणि पश्यामः. प्रथमः प्रश्नः, एङि पररूपम् इत्यस्य अभावे सन्धिः कः भविष्यत्? प्रोषति इत्यत्र. अत्र प्रोषति इति उदाहरणं. तत्र एङि पररूपम् एतस्य कार्यं तत्र भवति, परन्तु एतत् सूत्रं न भवति चेत् तत्र कः सन्धिः अभविष्यत् इति प्रश्नः. अत्र कः आशयः इत्युक्ते कस्य सूत्रस्य अपवादसूत्रम् एतदिति मया एतादृशं पृष्टम्. अतः वृद्धिरेचि इत्यस्य अपवादसूत्रम् एङि पररूपम्. अतः वृद्धिरेचि इत्यनेन वृद्धिकार्यं तत्र कृतं स्यात्. अतः प्रौषति इत्येतम् एतादृशम् अपरूपं स्यात्. परन्तु तत्र साक्षात् प्रश्नः कथं भवति, एङि पररूपम् इत्येतत् सूत्रं कस्य सूत्रस्य अपवादसूत्रं, तथा प्रष्टव्यमासीत्, परन्तु एतादृशं मया पृष्टम्. अस्तु, अग्रे राजा एजते. अत्र सन्धिं कुरु. अत्र कथं भवति, राजैजते इति रूपं. तत्र प्रायशः एजते इति दृष्ट्वा तत्र एजति इत्यस्य प्रेषते इति रूपं दृष्टवन्तः. तादृशं भवति इति मत्वा तत्र राजेजते इति लिखितं चेत् तत्र दोषः. अतः राजैजते इति रूपं. तृतीयः प्रश्नः, देशस्य अन्धुः इत्यत्र समासपदं निर्माय सन्धिं कृत्वा सन्धिनाम लिखत. अत्र समस्तपदं तु तत्र देशान्धुः इति तत्र शकारात् परम् आकारः, दीर्घः आकारः तत्र भवति. अत्र यदि शकन्धुः कर्कन्धुः तानि पदानि दृष्ट्वा अत्र देशन्धुः इति लिख्यते, तत्र दोषः. किमर्थम्? अत्र देशान्धुः अथवा देशन्धुः अयं शब्दः शकन्वादिगणे नास्ति. शकन्वादिगणे शकन्धुः कर्कन्धुः इमे द्वे एव अन्धुशब्देन भवति. देशान्धुः तत्र नास्ति. अतः तत्र सवर्णदीर्घसन्धिः भवति. अतः देशान्धुः इति रूपम्. चतुर्थः प्रश्नः, कर्कन्धुः इत्यत्र टेः पररूपम् उत अन्तिमवर्णस्य पररूपम्. अत्र पररूपम् अस्ति इति ज्ञातं. कर्क प्लस् अन्धु तत्र अन्तिमरूपं पररूपम् अस्ति इति ज्ञातं. तत्र अन्तिमवर्णस्य अकारस्य पररूपं वा अथवा टी संज्ञकस्य पररूपं वा इति चेत् तत्र टी संज्ञकस्य एव पररूपं. यद्यपि अत्र अन्तिमवर्णस्य पररूपं दृश्यते, परन्तु तत्र शकन्वादिषु अपि वाच्यं तच्च टेः इति उक्तम्. अत्र टेः एतत्तु सर्वेषु पदेषु अनुवर्तते. तत्र यत्र एकाधिक वर्णाः भवन्ति तत्रैव टेः इति तथा न स्वीकरणीयं. तत्र सर्वत्र अपि टेः एव भवति. अतः टेः पररूपमित्येव उत्तरम्. पुनः पतञ्जलिशब्दस्य व्युत्पत्तिं लिखित्वा विग्रहवाक्यमपि लिखत. अत्र पतति अञ्जलिः यस्मिन् इति विग्रहवाक्यम्. अत्र शकन्वादिगणत्वात् तत्र पररूपसन्धिः. अतः पतत् अञ्जलिः, तत्र अत् इति टी संज्ञकः कश्चन अवयवः. अतः तस्मिन् स्थाने पररूपं भवति. अतः पतञ्जलि इति रूपम्. अनन्तरं षष्ठमः प्रश्नः, तत्र कण्ठोष्टम् इत्यत्र कः सन्धिः, किञ्च सूत्रं. तत्र पररूपसन्धिः. ओत्वोष्टयोः समासे वा पररूपं वक्तव्यम् इति वार्तिकं. तेन वार्तिकेन तत्र पररूपसन्धिः विहितः. सप्तमः प्रश्नः, त्वं डैश्. तत्र उप इन् तिङ् एतेषां योजनेन तत्र किं रूपं भवति? एतद् रूपम् उपैषि इति रूपम्. अत्र इन् प्लस् तिङ्, अत्र त्वम् अस्ति इति कारणेन मध्यमपुरुष एकवचने एषि इति रूपम्. उप प्लस् एषि उपैषि इति रूपम्.
अनन्तरं एतत् युत्सु इत्यनेन तत्र वृद्धिकार्यं भवति। अस्तु, अग्रे ऊडादेशे कः सन्धिः एकम् उदाहरणं लिखत। अत्र ऊट् आदेशः यत्र यत्र भवति तत्र वृद्धिसंज्ञः सन्धिः भवति। एतत् युत्सु इत्यनेन सूत्रेण वृद्धिसन्धिः भवति। तेन विश्वावः इति एकम् उदाहरणं तत्र बहूनि उदाहरणानि अस्माभिः दृष्टानि। तत्र विश्वावः इति एकम् उदाहरणं। पुनः अक्षौहिणी इत्यत्र विग्रहः कः, कथमत्र वृद्धिः? अत्र अक्षाणाम् ऊहिणी इति विग्रहवाक्यं। तत्र अक्षादूहिण्याम् उपसङ्ख्यानम् इत्यनेन वार्तिकेन तत्र वृद्धिसन्धिः भवति। पुनः प्रादुः शैच्येषु इत्यस्य सर्वाण्यपि उदाहरणानि लिखत। इट्स् वेरि सिम्पल् वन्। अत्र यदि चन्दिविच्छेदम् अथवा पदविच्छेदं कुर्वन्ति तत्र ऊह ऊढ ऊढि एवम् उदाहरणे अत्र पञ्च यदि पदच्छेदं कृत्वा तत्र प्रा इति उपसर्गं योजयित्वा तत्र प्रौढः प्रौढः प्रौढिः प्रैषः प्रैष्यः एवम् उदाहरणानि लेखनीयानि। अनन्तरम् 11 प्रश्नः। दशार्णम् इत्यत्र वृद्धिः समासेष्वेव भवति, आम् अथवा न? न, समासेषु न। तत्र यत्र यत्र दशशब्दः ऋणशब्दात् पूर्वं भवति तत्र सर्वत्र वृद्धिसन्धिः भवति। तेन आरादेशः भवति। दशार्णम् इति रूपं, दशार्ण एतद् रूपं सर्वत्र भवति। अग्रे बालागमनम् इत्यत्र कः सन्धिः, किं सूत्रं? तत्र पररूपसन्धिः। बाल प्लस् आगमनं पररूपसन्धिः। तत्र सवर्णदीर्घसन्धिः नास्ति। तत्र किं सूत्रम्? ओमाङ्गश्च। किमर्थं? तत्र आगमनम् इत्यत्र आङ् इति प्रत्ययः तत्र अस्ति। अत्र आङ् परत्वात् तत्र पररूपसन्धिः तत्र भवति। अत्र प्रश्नाः सन्ति वा? एनी क्वश्चन्स् सो फार्? अस्तु, अग्रे चरामः तर्हि। अग्रे 13 प्रश्नः। रामेः इत्यस्य समासप्रक्रियां लिखत। अत्र अस्माभिः दृष्टं शिवेः इति उदाहरणम् अस्माभिः दृष्टं। तद्वदेव रामेः। अत्र राम प्लस् आङ् प्लस् एहि ततः परं कानि सूत्राणि भवन्ति इति एकवारम् अस्माभिः प्रक्रिया लेखनीया। यत्र शिवेः इत्यस्य प्रक्रियां दृष्टवन्तः तद्वदेव रामेः इत्यस्य अपि प्रक्रिया भवति। अनन्तरं होतृप्रकारः। अत्र सन्धिं कृत्वा रूपाणि दर्शय। तत्र होतृकारः ओतृकारः एवं रूपद्वयं भवति। अत्र नरसिंहकारः अपि भवति इति ज्ञेयम्। अत्र 15 प्रश्नः। तत्र पूर्वरूपसन्धिविधायकं सूत्रं किं, तस्य उदाहरणम् अस्मात् प्रश्नपत्रात् लिखत। अत्र एङि पदान्तात् अति इति एकं सूत्रं। तेन तत्र पूर्वरूपसन्धिः भवति। यत्र यत्र एङ् वर्णः अतिपरे भवति तत्र पूर्वरूपसन्धिः भवति इति दृष्टम्। अत्र उदाहरणं को भविष्यत्? एतद् उदाहरणम् अस्मिन् प्रश्नपत्रे एव अस्ति। अत्र प्रथमं प्रश्नं पश्यामः चेत् अत्र सन्धिः को भविष्यत् प्रौष्यति इत्यत्र अत्र को भविष्यति इत्येव तत्र उदाहरणम्। अनन्तरं बाला स्थूला ओतुं पश्यति। अत्र एतद् एकं वाक्यं। तत्र सन्धौ कृते स्थूलौतुम् उत स्थूलौतुम्, स्थूलोतुम् उत स्थूलौतुम् अत्र किं रूपं भवति? अत्र स्थूलौतुम् इति एकमेव रूपम्। अत्र विषयः कः चेत् तत्र ओत्वोष्ट्वयोः इति तत्र एकं वार्तिकम् अस्माभिः पठितं। यत्र यत्र समासः भवति तत्रैव पररूपसन्धिः विकल्पेन भवति इति नियमः तत्र। अत्र समासः नास्ति, अतः अत्र एकमेव रूपं स्थूलौतुम् इति एकमेव रूपं तत्र वृद्धिसन्धिः भवति। परन्तु यत्र स्थूलः ओतुः तथा भवति तर्हि तादृशकर्मधारयसमासः भवति तत्र रूपद्वयं भवति। स्थूलोतुः तथा स्थूलौतुः एवं रूपद्वयं तत्र भवति।
अतः अत्र एकमेव रूपम्। अनन्तरम् अपेधिधत् इत्यत्र पररूपसन्धिः आम् अथवा न, अत्र पररूपसन्धिः नास्ति, अत्र गुणसन्धिः। अत्र अप प्लस् इदिधत् इदिधत् इति रूपं यथा प्रा इदिधत् क्षम्यतां प्रा इदिधत् तथा अप इदिधत् इति रूपम्, अतः अपेधिधत् इति रूपम्, अतः अत्र गुणसन्धिः। पुनः स्वैरिङ् इत्यनेन एकं वाक्यं निर्मातु, अत्र अर्थमपि लिखत इति उक्तम्। अत्र स्वेन गच्छति इति स्वैरिङ् इति प्रयोगः, स्वैरिङ् इति प्रातिपदिकं। पुनः रोगी स्वैरि कम्पते इति एकम् उदाहरणं, किमपि उदाहरणं लिखितुं शक्यते। पुनः 19 प्रश्नः, कामार्ता हि प्रकृतिकृपणाश्च क्षम्यतां कामार्ता हि प्रकृतिकृपणाश्चेतनाचेतनेषु अत्र विद्यमानान् सर्वान् सन्धीन् अच् सन्धि हल् सन्धि विसर्गसन्धीन् लिखत। अत्र एतद् वाक्यं तु मेघदूते विद्यते, अतः तद् वयं स्वीकृतवान् साक्षात्। अत्र कामार्ताः हि प्रकृतिकृपणाः चेतनाचेतनेषु, तथा पश्यामः चेत् तत्र कामार्ताः, अत्र काम प्लस् ऋत, कामेन ऋतः तादृशाः इति अर्थः। अत्र बहुव्रीहि समासः, क्षम्यतां तत्पुरुषसमासः। अत्र आरादेशः भवति, यत्र ऋतशब्दः भवति तत्र आरादेशः भवति इति अस्माभिः दृष्टम्, अतः कामार्ताः इति वृद्धिसन्धिः। पुनः कामार्ताः हि, अत्र विसर्गस्य लोपः, अत्र कामार्ता हि। पुनः प्रकृतिकृपणाश्चेतनाचेतनेषु, अत्र प्रकृतिकृपणाः चेतनाचेतनेषु, तत्र विसर्गस्य सकारे कृते ततः परं शकारादेशः, श्चुत्वसन्धिः। पुनः चेतनाचेतनेषु, तत्र चेतन प्लस् अचेतन, अत्र चेतन अचेतन चेतनाचेतनेषु, तत्र सवर्णदीर्घसन्धिः। अस्तु, इदानीं 20तमः प्रश्नः, प्रौढवत्या गृहे अस्ति प्रौढवत्सा। अत्र प्रौढवत्याः महिलायाः गृहे अस्ति प्रौढवत्सा इति सम्पूर्णं वाक्यं भवितुम् अर्हति। तत्र सन्धिदोषः अस्ति चेत् निवर्तय। अत्र सन्धिः कः कृतः, दोषः अस्ति वा, कः सन्धिः अस्ति, गृहे अस्ति, तत्र गृहे अस्ति, तत्र पूर्वरूपसन्धिः, अत्र येङि पदान्तात् अति तत्र भवति, तत्र दोषः नास्ति। अत्र दोषः अत्र प्रौढशब्दे एव भवति। अत्र प्रौढी तत्र वृद्धिसन्धिः भवति इति ज्ञातं, परन्तु यत्र प्रौढवान् इति तदेव रूपम् अन्यत्र भवति चेत् तत्र वृद्धिसन्धिः न भवति। अतः प्रौढवत्याः महिलायाः, अत्र प्रौढवती, तत्र प्रौढवान् तद्वत् भवति, अतः तत्र वृद्धिसन्धिः न भवति। अतः तत्र प्रौढवत्याः इत्येव रूपं। प्रौढवत्याः गृहे अस्ति प्रौढवत्सा। अत्र प्रौढवत्सा, तत्र प्रौढ इति शब्दः अत्र प्रौढावत्सा इति कर्मधारयसमासः, तत्र वृद्धिसन्धिः भवति। अतः प्रौढवत्याः गृहे अस्ति प्रौढवत्सा इत्येव शुद्धं वाक्यम्। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।